अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। श्वः प्रभृति समारप्स्यमानाय प्रावृट् सत्राय केन्द्रप्रशासनं सर्वतः सज्जम्। संसदीय कार्यमन्त्री उक्तवान् आंकिकीय व्यवस्था स्यात् सदनगतं कार्यजातम्। अद्य सदनं सुचारुतया चालयितुं सर्वदलीय सभा अस्ति आहूता। भारतस्य चतुर्णां यूरोपीय देशानां च मध्ये मुक्तवाणिज्यिकसहमतिः अक्टोबर् मासस्य प्रथमदिनाङ्कादारभ्य कार्यान्विता स्यात्। भारते 10 लक्षजनाः प्रत्यक्षवृत्त्यवसरान् प्राप्तुं शक्नुयुः। केन्द्रीयमन्त्री पीयूषगोयलः उक्तवान् देशस्य हितं सर्वतः उपरि इति। वर्षान्तं यावत् स्वदेशे निर्मिताः स्युः अर्धचालकसञ्चिकाः। तेलंगाना प्रवासे गतः केन्द्रीयमन्त्री अश्विनी वैष्णवः विज्ञापितवान् एतस्मिन् विषये 27-अधिक-द्विसहस्रतमाब्दं यावत् बुलेट् ट्रेन् इत्येतस्य अपि परिचालनं सम्भवेत् भारते इत्यपि केन्द्रीयमन्त्रिणा सबलं संसूचितम्। यूक्रेन देशस्य राष्ट्रपतिः जेलेन्स्की इत्यसौ रशिया देशसमक्षं शान्तिवार्तार्थं नवीनप्रस्तावम् उपस्थापितवान्। यूक्रेन रशिया देशयोः मिथः संवादः अग्रिमसप्ताहे भवितुमर्हः। अथ क्रीडावार्तासु हंगेरी देशे आयोजितायां मल्लक्रीडाशृङ्खलायां भारतस्य भद्रं प्रदर्शनं। भारतेन स्वर्णपदकद्वयेन रजतपदकद्वयेन कांस्यपदकद्वयेन च सह स्वाभियानं सफलतया समाप्तम्। साम्प्रतं वार्ताः विस्तृतीकृताः। केन्द्रप्रशासनम् आगामि प्रावृट् सत्रात् प्राक् सर्वदलीयोपवेशनं समाहूतवत्। आयोक्ष्यमाणे एतस्मिन् समुपवेशने सुचारुरीत्या सदनस्य कार्याचरणानि समाश्रित्य सर्वैः दलैः आग्रहः विधास्यते। ऐषमः संसदः प्रावृट् सत्रं जुलै मासस्य 21 दिनाङ्कतः समारभ्य ऑगस्ट मासस्य 21 दिनाङ्कं यावत् प्रचलिष्यति। तावदेतस्मिन् अवधौ आहत्य 21 उपवेशनानि भविष्यन्ति। संसदीय कार्यमन्त्री किरेन रिजिजुः इत्यसौ उक्तवान् यत् प्रशासनं संसदि समुत्थाप्यमानेषु प्रसङ्गेषु चर्चार्थं सर्वथा तत्परमस्ति, यत्र आंकिकीय व्यवस्थानुगुणं सर्वं दृष्टिपथम् आयास्यति। भारतस्य चतुर्णां यूरोपीय देशानां च मध्ये मुक्तवाणिज्यिकसहमतिः अक्टोबर् मासस्य प्रथमदिनाङ्कात् आरभ्य कार्यान्विता भवेत्। वस्तुतः एतेन भारते 10 लक्षजनाः प्रत्यक्षवृत्त्यवसराः उत्पन्नाः भविष्यन्ति। एतस्मिन्नेव विषये केन्द्रीयमन्त्री पीयूषगोयलः विशिष्य उक्तवान् यत् वस्तुतः वृत्त्यवसरैः देशस्य विकासः भविष्यति। अथ अस्माकं प्रशासनस्य अपि तावत् दायित्वं यत् वस्तुतः देशस्य हितम् एव सर्वतः उपरि इति। केन्द्रीय सूचना प्रसारण मंत्री अश्विनी वैष्णवः IIT इत्येतस्य हैदराबादनगरस्य भारतीय प्रौद्योगिकी संस्थानस्य 14 दीक्षान्तसमारोहे सहभागं वहितवान्। केन्द्रीयमन्त्री विभिन्नपाठ्यक्रमेषु उत्तीर्णेभ्यः विद्यार्थिभ्यः उपाधीन् प्रदत्तवान्। केन्द्रीयमन्त्री तावत् एतस्मिन् अवधौ दीक्षान्तसमारोहगतं कार्यक्रमम् अपि सम्बोधितवान्। असौ उक्तवान् यत् प्रशासनं 60 संख्याकेभ्यः सेमीकण्डक्टर् इत्येतेभ्यः अर्धचालकसंयन्त्रेभ्यः स्वीकृतिं प्रदत्तवत्। शीघ्रमेव भारतं विश्वस्य शीर्षेषु 5 संख्याकेषु अर्धचालकप्रविधिसम्पन्नेषु देशेषु सम्मिलितः भविष्यति। Today, as we speak, already we have 6 units which are under construction. The first made in India chip, manufactured in India chip on a commercial scale, will be manufactured in this year 2025. The way we have created the talent pool, the way we are promoting the design, and the way we are going deeper into the capital equipment and the materials required for semiconductors, India will become one of the top 5 semiconductor nations in the world in the coming years. तावत् केन्द्रीय मंत्री अश्विनी वैष्णवः भारत सेमीकंडक्टर मिशन इत्येतस्य अभियानविशेषस्य अन्तर्गतम् IIT इत्येतस्य हैदराबाद स्थितस्य संस्थानस्य सक्रियां भूमिकामपि प्रशंसितवान्। To develop talent, we have given
the latest EDA tools from Cadence, Synopsys, and Siemens to about 270 colleges and institutions. IIT Hyderabad is one of the very active users of these tools. 700 students have utilized these tools for approximately 3 lakh hours over the last 6 months. Out of the 20 chipsets which have been designed by students using these tools from across the country, starting from IIT Jammu to here in IIT Hyderabad, 8 semiconductor chips have already been taped out, designed by students and manufactured using the tools provided by India Semiconductor Mission. युव प्रकरण खेल मंत्रालयेन ह्यः आरभ्य जुलै मासस्य 20 दिनाङ्कं यावत् उत्तरप्रदेशस्य वाराणसी नगर्याः रुद्राक्ष कन्वेंशन सेंटर इत्याख्ये सम्मेलनकेन्द्रे विकसित भारत के लिए नशामुक्त युवा इत्येतस्मिन् विकसित भारताय दुर्व्यसनमुक्त युव विषये युवाध्यात्मिक शिखर सम्मेलनम् आयोज्यते। एतस्मिन् सम्मेलने केन्द्रीय श्रम मंत्री मनसुख मांडवीयाः मुख्यातिथित्वेन सभाजितः। तत्र हिमाचलप्रदेशस्य राज्यपालः शिवप्रताप शुक्लः, केन्द्रीय संस्कृति पर्यटन मंत्री गजेन्द्र सिंह शेखावतः, केन्द्रीय सामाजिक न्याय अधिकारिता मंत्री वीरेन्द्र कुमारः अथ अन्ये च वरिष्ठाः नेतारः समुपस्थिताः आसन्। एतस्मिन् सम्मेलने देशस्य शतसंख्याकानाम् आध्यात्मिक सामाजिक सांस्कृतिक संघटनानां 500 संख्याकाः युवप्रतिनिधयः उपस्थिताः समभवन्। अत्र क्रमे मनसुख मांडवीयाः प्रोक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः 47-अधिक-2030 विकसित भारतस्य संकल्पः अस्ति, यदर्थं दुर्व्यसनमुक्ताः युवानः एव भारतीयां विकासशक्तिं संवर्धयेयुः इति। आज एडिक्शन नशा देश में और दुनिया में एक बड़ी समस्या के रूप में हमारे सामने खड़ा है। हमारे देश के युवाओं की लाइफ को बर्बाद करता है, उसके जीवन को बर्बाद करता है। ये समस्या विकराल बनती जा रही है। प्रधानमंत्री जी ने कई बार अपनी मन की बात में और सार्वजनिक कार्यक्रम में देश के युवा एडिक्शन से दूर रहे, नशा मुक्त हो, उसके लिए बात कही। हमें युवा फॉर नशा मुक्त विकसित भारत बनाना है। युवाओं के द्वारा नशा मुक्ति का अभियान को आगे बढ़ा के जन जागरण करना है कि हम सब लोग सामूहिक तौर पर एक संकल्प करें, एक कार्ययोजना बनाए। ये कार्ययोजना 5 साल तक इंप्लीमेंट करके हम विकसित भारत में युवाओं को नशा मुक्त होके अपना कॉन्ट्रीब्यूशन करने के लिए प्रेरित करें। महाराष्ट्र राज्ये हिन्दीभाषिणां विरुद्धं जातं संघर्ष प्रकरणमाधृत्य उच्चतमन्यायालये राज ठाकरे इत्येतं विरुध्य याचिका प्रस्तुता अस्ति। भाषाविवादस्य प्रकरणे मुम्बईनगरस्य अधिवक्ता घनश्यामदयालु उपाध्याय इत्यसौ उच्चतमन्यायालये याचिकामेतां प्रस्तुतवान्। प्रस्तुतायां याचिकायाम् आरोपः अस्ति यत् राज ठाकरे इत्येतेन सह तस्य दलस्य कार्यकर्तारः अन्येभ्यः राज्येभ्यः समागतान् जनान् विरुध्य हिंसाचरणं कुर्वन्ति अथ भाषायाः आधारेण पृथक्तावादपरां कुत्सितां राजनीतिं समाचरन्ति इति। महाराष्ट्र राज्यस्य मुख्यमंत्री देवेन्द्र फडणवीसः अनतिचिरमेव विधानपरिषदि महत्वपूर्णां घोषणां कृतवान् यदि कश्चन अपि जनः हिन्दू बौद्ध सिख धर्मेषु कमपि अन्यं धर्मं पश्चात् आत्मसात् करोति उत वा अवैधपत्राणाम् आधारेण आरक्षणगत सौविध्यस्य लाभं गृह्णाति तर्हि तस्य जनस्य जातिप्रमाणपत्रं निरस्तं भविष्यति इति। मुख्यमंत्री संसूचितवान् यत् यदि सम्बद्धः जनः प्राशासनिकवृत्त्यवसराणां किं वा अन्यासां प्राशासनिकयोजनानां लाभं स्वीकृतवान् स्यात् तर्हि तस्य विरुद्धमपि कठोरं विधिगतकार्याचरणं विधास्यते। एतेन सहैव आरक्षणस्य लाभं स्वीकृत्य यदि अन्यः जनः निर्वाचने प्रतिभागितां कृतवान् स्यात् तर्हि तस्य अपि निर्वाचनगता वैधता स्वतः एव समाप्ता भविष्यति। एतदर्थं महाराष्ट्र विधानपरिषदि मुख्यमंत्री फडणवीसः तावत् सूचितवान् यत् महाराष्ट्र राज्य प्रशासनं शीघ्रमेव कठोरं धर्मान्तरण विरोधि विधिम् आनेष्यति इति।
राष्ट्रीय स्वयंसेवक संघस्य आनुषंगिक संघटनभूतः शिक्षा संस्कृत्योत्थानन्यासः जुलै मासस्य 25 दिनाङ्कतः 28 दिनाङ्कं यावत् आदिशङ्कराचार्यस्य जन्मभूमौ केरलराज्यस्य कालडी क्षेत्रे ज्ञानसभाम् आयोजयिष्यति। एतस्य न्यासस्य राष्ट्रीयसचिवः अतुल कोठारी इत्येषः राजधान्यां दिल्ल्यां पत्रकारवार्ताक्रमे सूचितवान् यत् निर्धारितकार्यक्रमस्य प्रथमे दिनद्वये राष्ट्रीयचिन्तनोपवेशनस्य आयोजनं राष्ट्रीय स्वयंसेवक संघप्रमुखस्य डॉक्टर मोहन भागवतस्य सान्निध्ये सम्पत्स्यते। तावत् जुलै मासस्य 27 दिनाङ्के शिक्षायां भारतीयता इत्येतस्मिन् विषये सार्वजनिककार्यक्रमः अपि प्रस्तावितः अस्ति इति सूच्यते, यत्र डॉक्टर मोहन भागवतस्य अपि व्याख्यानं सुनिश्चितप्रायम्। राष्ट्रीय स्वयंसेवक संघ के सरसंघचालक डॉक्टर मोहन भागवत जी 4 दिन हमारे बीच में उपस्थित रहेंगे। हमने वहाँ केरल के लोगों के लिए अलग स्वतंत्र कार्यक्रम भी रखा है, क्योंकि केरल में है तो उनकी आग्रह था कि भाई हमारे लिए केरल की शिक्षा के लिए आप विशेष बात करिए। तो हमने वहाँ के शिक्षाविदों का एक अलग से सम्मेलन भी रखा है, एक बड़ी सभा का भी आयोजन किया है। उसमें केरल की शिक्षा का गुणवत्ता विकास, क्वालिटी इम्प्रूवमेंट, इस पर हमारा फोकस रहेगा और केरल की जो विशेषता है उनको कैसे शिक्षा के साथ जोड़कर आगे बढ़ाया जा सकता है, इस पर वहाँ चिंतन मंथन होगा। उसमें वहाँ के गवर्नर भी उपस्थित रहने वाले हैं। रॉयल चैलेंजर्स बेंगलुरु इत्येतस्य दलस्य जयोत्साहक्रमे बेंगलुरुनगरस्य एम चन्नास्वामी इत्याख्य क्रीडाङ्गणात् बहिः जातं जनसम्भ्रमप्रकरणमालक्ष्य कर्णाटकप्रशासनेन पूर्वापेक्षया अन्यः एव मार्गः स्वीकृतः अस्ति। राज्यप्रशासनेन सम्प्रति जनसम्भ्रमार्थम् आरक्षिव्यवस्थायाः एव दोषभाक्त्वं ख्यापितम्। राज्यप्रशासनेन अचिरादेव न्यायालये आरोपितं यत् आरक्षिव्यवस्थायाः एव त्रुटिः एषा। एतया व्यवस्थया पूर्वमेव अधिकृतानुमतिं विना आयोजनं निस्तारणीयमासीत्। ध्यातव्यमस्ति यत् पूर्वं राज्यप्रशासनेन जनसम्भ्रमार्थं रॉयल चैलेंजर्स बेंगलुरु इत्येतत् दलं सम्बद्धं प्रबन्धनं च दोषित्वेन आरोपितम् आसीत्। यूक्रेन देशस्य राष्ट्रपतिः जेलेन्स्की इत्यसौ रशियादेशस्य समक्षं शान्तिवार्तार्थं नवीनप्रस्तावम् उपस्थापितवान् अस्ति। यूक्रेन रशियादेशयोः मिथः तावत् संवादः अग्रिमसप्ताहे भवितुमर्हः इति सम्भाव्यमानम्। ब्रिटेन देशे लोकतान्त्रिकसहभागितां संवर्धयितुं प्रशासनेन अनतिचिरमेव महत्त्वपूर्णः निर्णयः गृहीतः। एतदनु 16 वर्षायुर्वर्गस्य किशोराः अपि तत्र साम्प्रतं मतदानं कर्तुं समर्थाः भविष्यन्ति। अवधेयं यत् गतवर्षे निर्वाचनात् प्राक् ब्रिटेन देशस्य संसदः निर्वाचनेषु मतदानं कर्तुम् आयुर्वर्गे न्यूनतायाः सङ्कल्पः साम्प्रतिकेन नेतृत्वयुतेन दलेन कृतः आसीत्। तावत् स्कॉटलैंड वेल्स इत्यत्र पूर्वतः एव क्षेत्रीयनिर्वाचनेषु 16 वर्षतः 17 वर्षायुर्वर्गस्य किशोराः मतदानं कुर्वन्ति। इदानीं ब्रिटेन देशः अपि तेषां देशानां सूच्यां सम्मिलितः, यत्र मतदानार्थम् आयुसीमा 16 वर्षस्य कृता अस्ति। प्रियाः दर्शकाः, साप्ताहिकस्य वार्तावली इत्याख्यस्य संस्कृतकार्यक्रमस्य 1,500तमस्य अङ्कस्य पुनः प्रसारणं भवन्तः अद्य प्रातः 7:30 द्रष्टुं शक्नुवन्ति। पश्यन्तु तावत् सम्बद्धं प्रचारचलच्चित्रम् एतत्। रत्नदीपः प्रकाशते। मम जन्मभूमि मेक्सिको, मम धर्मभूमि केनडा, परन्तु मम हृदयक्षेत्रे भारतम्। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।